तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम्। वीरेशं तं नमाम्यहम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मतं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारं शङ्खचक्रगदाधरं सहस्रशिरसं श्वेतं पतञ्जलिमुपास्महे। कथं तर्हि मे शब्दाः प्रतिपत्तव्याः इति मूलात् पठनीयम्। नाम साधुशब्दाः उपदेष्टव्याः वा अपशब्दाः उपदेष्टव्याः वा अथवा उभये अपि उपदेष्टव्याः वा इति संशयं कृत्वा उभयोपदेशः गुरुभूतः तदपेक्षया अन्यतरोपदेशः लघीयान्। तत्रापि अपशब्दानां बाहुल्यात् साधुशब्दोपदेशः कर्तव्यः। स च उपदेशः प्रतिपदपाठेन कर्तव्यः इति प्रश्नः कृतः, कर्तुं शक्यो वा इति। अनन्तरं स च उपायः अनभ्युपायः। चतुर्भिः प्रकारैः विद्या उपयुक्ता भवति। तत्र आगमकालेनैव आयुः पर्युपयुक्तं भवति। एवञ्च शब्दानां प्रतिपत्तौ प्रतिपदपाठः अनभ्युपायः, समीचीनः उपायः न इति प्रतिपादितम्। एतावता पारिशेष्यात् साधुशब्दानाम् उपदेशः कर्तव्यः इति। तर्हि साधुशब्दानाम् उपदेशः कर्तव्यः इत्युक्ते प्रतिपदपाठः कर्तुं न शक्यः इति पूर्वमुक्तम्। अतः इदानीं पृच्छ्यते कथं तर्हि मे शब्दाः प्रतिपत्तव्याः। इमे इमे इत्यनेन साधुशब्दाः किञ्चित् सामान्यविशेषवत् लक्षणं प्रवर्त्यम् येन अल्पेन यत्नेन महतो महतः शब्दौघान् प्रतिपद्येरन्। किं पुनस्तत् उत्सर्गापवादौ कश्चित् उत्सर्गः कर्तव्यः कश्चित् अपवादः। लक्षणं नाम सूत्रम्। किञ्चित् तादृशं सूत्रं प्रणेतव्यम्। कीदृशम् इत्युक्ते सामान्यविशेषवत्। सामान्यञ्च विशेषश्च सामान्यविशेषौ अस्य स्तः इति सामान्यविशेषवत् इति मधुबयम्। सामान्यविशेषवत् इत्यत्र। तथा च
सामान्यवत् सामान्यधर्मवत् लक्षणं प्रणेतव्यम् विशेषधर्मवत् लक्षणं प्रणेतव्यम् नाम किंचित् सूत्रं सामान्यधर्मपुरस्कारेण कञ्चन अर्थं विधत्ते किंचित् सूत्रं विशेषधर्मपुरस्कारेण कञ्चिदर्थं विधत्ते विशेषधर्मपुरस्कारेण इत्यनेन अपवादतया इति शेषः बोध्यः एवञ्च उत्सर्गापवादौ कश्चित् उत्सर्गः कर्तव्यः नाम किञ्चित् सामान्यसूत्रं कर्तव्यम् सामान्यविशेषौ यस्मिंस्तत् सामान्यविशेषवत् अन्यपदार्थः लक्षणं सूत्रम् एवञ्च सामान्यधर्मघटितसूत्रमेकं भवेत् अनन्तरं तत्रैव तद्बाधकतया विशेषधर्मघटितं सूत्रं भवेत् एवञ्च महतो महतः शब्दौघान् प्रतिपद्येरन् एतेन अल्पेन लघुभूतेन यत्नेन सामान्यविशेषधर्मपुरस्कारेण सूत्रकरणेन महतो महतः शब्दौघान् प्रतिपद्येरन् महदपेक्षयापि यद् इतोपि महद् भवति अथवा विप्सायां द्विर्वचनं महतो महतः शब्दौघान् नाम अधिकाधिकशब्दान् प्रतिपदपाठे रामशब्दे उपदिष्टे कृष्णशब्दः पुनः उपदेष्टव्यः किन्तु इदानीं रामशब्दप्रक्रियायाम् उपदिष्टायां कृष्णादिशब्दप्रक्रिया अपि उपदिष्टप्राया एव इति कृत्वा तत् प्रक्रियामपि जानन्ति इति हेतोः तत् शब्दानपि प्रतिपद्यन्ते व्युत्पत्सवः एवञ्च एकस्य अकारान्तशब्दस्य प्रक्रियायां ज्ञातायां सर्वेपि तथाविधाः शब्दाः ये वर्तन्ते तेषामपि प्रक्रिया अवगतप्राया एव भवति इति कृत्वा महतो महतः शब्दौघान् प्रतिपद्येरन् यथा कर्मण्यन् आतोनुपसर्गे कः इत्यादि कर्मवाचके उपपदे अण् प्रत्ययः विधीयते कुम्भं करोति इति कुम्भकारः तस्य अपवादः आतोनुपसर्गे कः गां ददाति अथवा गाः ददाति इति वा इदानीं गाः ददाति इत्यत्र कर्मण्यन् इत्यनेन अण् प्रत्यये प्राप्ते तं बाधयित्वा आतोनुपसर्गे कः इति कप् प्रत्ययः विधीयते एवञ्च गोदा का आतोलोप इति च इत्यनेन आकारस्य लोपे गो द आ गोदा सुवादिषु कार्येषु कृतेषु गोदः कम्बलदः एवमेव सर्वत्रापि सामान्यधर्मयुक्तं सूत्रमेकं तत्तद्विषये एवं विशेषधर्मयुक्तं सूत्रमेकं संज्ञाविषयेऽपि हलन्त्यं न विभक्तौ तु स्मः निषेधोऽपि अपवादः अतः तत्र सामान्यविशेषधर्मभावेन अत्र ये अंशाः वर्तन्ते व्याकरणे प्रतिपाद्यतया गुणः वृद्धिः एवं इतरकार्याणि तत्र सर्वत्रापि प्रतिविषयं सामान्यधर्मनिमित्तकतया एकं कार्यं विधीयते एवं विशेषधर्मनिमित्तकतया एकं कार्यं विधीयते एत्येतद्यूट्सु पररूपगुणापवादः इति उच्यते एवञ्च एङ्पररूपम् इत्यनेन पररूपे प्राप्ते पुनः तत्र बाधित्वा वृद्धिर्विधीयते अथवा ऊड् विषये
विश्व ऊह इत्यस्ति चेत् तत्र आद्गुणः इत्यनेन गुणे प्राप्ते वृद्धिर्विधीयते। एवञ्च उत्सर्गापवादभावेन सर्वं शास्त्रं प्रणेतव्यं तत्तत् विशेषविषयकतया अथवा विशेषविषयकतया इत्युक्ते गुणशास्त्रे नाम गुणप्रकरणं वृद्धिप्रकरणं तथा स्वीकृत्य तत्र उत्सर्गापवादभावः आश्रयणीयः। एवं सर्वेष्वपि प्रकरणेषु यावन्ति कार्याणि विहितानि सर्वत्र एवमेव उत्सर्गापवादभावः आश्रयणीयः। एवञ्च सर्वेऽपि शब्दाः ज्ञायन्ते इति आशयः लघुना यत्नेन। ननु तदात्मकत्वात् लक्षणस्य मतोः अनुपपत्तिः अतः सामान्यविशेषौ। तदात्मकत्वात् तदात्मकत्वात् इत्युक्ते सामान्यात्मकतया एव वर्तते। सामान्यशास्त्रं विशेषशास्त्रम् इति उच्यते खलु। पुनः मतः कथम् इत्युक्ते अत्र लक्षणम् इत्यनेन एकैकं लक्षणम् इति न किन्तु जातौ अतः सम्पूर्णशास्त्रे सामान्यविशेषभावः आश्रियते। सम्पूर्णप्रकरणे एकैकस्मिन् प्रकरणे गुणप्रकरणे वृद्धिप्रकरणे संज्ञाप्रकरणे तत्तत् संज्ञाप्रकरणे सम्प्रसारणप्रकरणे णत्वप्रकरणे षत्वप्रकरणे एवं सर्वत्रापि तत्तत् प्रकरणे सामान्यविशेषवद्भावः आश्रयते। सामान्यविशेषवत्वं लक्षणे वक्तव्यम्। लक्षणं शास्त्रमित्यर्थः। कथञ्जातीयकः पुनरुत्सर्गः कर्तव्यः। कथञ्जातीयकः अपवादः। भाष्ये कथञ्जातीयकः इति केन प्रकारेण इत्यर्थः। एतेन एवं जातीयकेन शास्त्रेण सुशब्दोपदेशप्रवृत्तिः पाणिनेः उचिता इति सूचितम् इति। केन प्रकारेण इत्यर्थः इति व्याख्यातम्। प्रकारवचने जातीयर् इति। प्रकारवचने जातीयर् इति कथनात् अयं प्रकारवति वर्तते इति नागेशमतम्। प्रकारवचने थाल् इति वर्तते। कथञ्जातीयकेन इदमस्थमुः इत्थञ्जातीयकेन इत्यादिषु सोऽपि तस्मिन्नेव अर्थे वर्तते। कैयटः वदति जातीयर् प्रत्ययः प्रकारवति वर्तते नाम सादृश्यवति वर्तते। सादृश्यवद्विशेष्यकबोधजनकत्वम् अस्य। सादृश्यरूपधर्मवान् सदृशः यः वर्तते तं बोधयति। एवं थाल् प्रत्ययः अपि तथैव। तेन किं भवति इत्युक्ते यथा हरिस्तथा हरः। यथा हरिस्तथा हरः इत्यत्र हरिहरयोः सादृश्यमुच्यते। किन्तु इदानीं यथा हरिः इत्यनेन यत्प्रकारः हरिः इति न यत्प्रकारकः नाम ये धर्माः हरौ वर्तन्ते
तद्धर्म विशिष्टः यः हरिः वर्तते तथैव हरः अपि हरे अपि ते एव गुणाः सन्ति इति कृत्वा तद्गुणवत्वम् अथवा तद्धर्मवत्वं हरे अपि अस्ति इति कृत्वा यद्गुणकः हरिः तद्गुणकः हरः इति सादृश्यवन्तमेव अर्थं बोधयति इति उच्यते। नाम सादृश्यमात्रं बोध्यते वा सादृश्यवान् पदार्थः बोध्यते वा इत्युक्ते सादृश्यवान् पदार्थः बोध्यते इति निर्णीतम्। तत्र च केवलं प्रकारे थाल् इति वा अथवा प्रकारे जातीयर् इति वा वक्तव्ये प्रकारवचने इत्यत्र वचनग्रहणसामर्थ्यात् प्रकारवन्तमर्थम् इत्युक्ते तत्र प्रकारः सादृश्यं प्रकारतया भासते विशेषणतया भासते। एवञ्च सादृश्यप्रकारक सादृश्यवद्विशेष्यक बोधजनकत्वम् ईदृशस्थले स्वीक्रियते इति नागेशेन तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यादिषु व्याख्यातम् उद्योते। किन्तु अत्र तु केन प्रकारेण इत्यर्थः इत्येव, अर्थात् प्रकारवन्तमर्थं न बोधयति किन्तु प्रकाररूपम् अर्थं बोधयति इति व्याख्यायते इति तु भेदः अस्ति। एवञ्च कथं जातीयकः पुनरुत्सर्गः इत्युक्ते केन प्रकारेण उत्सर्गः कर्तव्यः, उत्सर्गसूत्रं कथं कर्तव्यं, कथम् उपदेष्टव्यम्, एवं कथं जातीयकः अपवादः। एवम् इतोपि अस्य शब्दस्य विषये स्फुटतया तत्र उद्योते व्याख्याने वर्तते कयटे च तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रे तत् पश्यन्तु। तत्र तु प्रकारवद्विशेषिकबोधजनकत्वम् एव अस्ति इति यः निर्णयः कृतः सः अनुदितः तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रे। ततोपि स्पष्टतया द्रष्टव्यं चेत् तदानीं प्रकारवचने जातीयर् एवं प्रकारवचने थाल् इति सूत्रादिषु विचारः द्रष्टव्यः। नागेशेन उदाहरणं तु यथा हरिस्तथा हरः इति उदाहरणं दत्तम्। अतः किन्तु सादृश्यं फलतः लभ्यते, नाम प्रकारतया भासते, सादृश्यवान् एव मुख्यतया बोध्यते इति तस्य आशयः। परिभाषेन्दुशेखरेऽपि अयं तु न तथा इति, अयम् अनुबन्धः सादृश्यम् इति न भवति, सादृश्यवान् इति वक्तव्यम्। अयं तु न तथा तदर्थभूते विधेये कदाप्यदर्शनात् इत्यस्ति। अयं तु न तथा इत्युक्ते अयं तथा इत्युक्ते अयम् इत्यनेन धर्मी बोध्यते चेत् तथा इत्यत्रापि धर्मी एव बोद्धव्यः, नाम सादृश्यवान् यः स एव बोद्धव्यः, तदानीमेव सामानाधिकरण्यं सङ्गच्छते। नो चेत् अयं नाम अयम् अनुबन्धवर्णः प्रकारः इति लभ्यते। तर्हि प्रकारः नाम सादृश्यम्, अनुबन्धः अयं तु वर्णः, अतः वर्णः सादृश्यं न, वर्णः सादृश्यवान् भवति। अतः सादृश्यवद्विशेष्यकबोधजनकत्वं थाल् प्रत्ययस्य इतरत्र अनेन व्यवस्थापितं, तथा प्रयोगाः अपि अनेन कृताः। तर्हि अत्र तु केन प्रकारेण इति व्याख्यातवान् भावप्रधाननिर्देशो वा इति वा वक्तव्यम्। केन प्रकारेण इत्यर्थः एतेन एवं जातीयकेन शास्त्रेण सुशब्दोपदेशप्रवृत्तिः पाणिनेः उचिता इति सूचितम्।
एवं जातीयकेन शास्त्रेण एवं प्रकार पुनः अत्र शास्त्रेण अत्र तु एवं जातीयकेन इत्यत्र तु सादृश्यवान् एव भवति यतः एवं जातीयकं सादृश्यं न सादृश्यवत् किं तत्र शास्त्रम् अतः एवं जातीयकेन शास्त्रेण इति अत्र सम्यगेव अस्ति केन प्रकारेण इत्यत्र तु प्रकारतया भासमानः अर्थात् विशेषणतया भासमानः अथवा अवच्छेदकतया भासमानः यः अर्थः सादृश्यं स एव विशेष्यतया उपपादितः पूर्वम् केन प्रकारेण इत्यत्र किन्तु एवं जातीयकेन शास्त्रेण इत्यत्र तु जातीय प्रकारवचने सादृश्यवति एव अतः शास्त्रेण इत्यनेन समानाधिकरण्यमपि सङ्गच्छते नो चेत् शास्त्रं सादृश्यं न समानाधिकरण्यं नास्ति एवं जातीयकेन शास्त्रेण सुषुप्तोपदेशप्रवृत्तिः पाणिनेः उचिता इत्युक्ते सामान्यविशेषधर्मपुरस्कारेण साधुशब्दानाम् उपदेशं कर्तुं पाणिनेः आचार्यस्य प्रवृत्तिः समीचीना भवति इत्याशयः तर्हि उत्सर्गः कथं कर्तव्यः सामान्येन उत्सर्गः कर्तव्यः तद्यथा कर्मण्यन् तस्य विशेषेण अपवादः कर्तव्यः तस्य सामान्यस्य विशेषेण विशेषः नाम भेदः भेदयुक्तः इति तात्पर्यम् एवञ्च विशेषेण भेदयुक्तेन अपवादः कर्तव्यः तद्यथा आतोनुपसर्गे कः किं पुनराकृतिः पदार्थः आहोस्विति द्रव्यम् एवञ्च पूर्वम् एतावता ग्रन्थेन सामान्यविशेषवत् लक्षणं प्रवर्त्यम् इत्युपपादितम् इदानीम् आकृतिः पदार्थो वा अथवा द्रव्यं पदार्थो वा जातिः पदार्थो वा अथवा व्यक्तिः पदार्थो वा अयं विचारः मीमांसकैः नैयायिकैश्च कृतः व्यक्तिरेव पदार्थः इति चेत् तदानीं व्यक्तीनाम् आनन्त्यात् अनेकव्यक्तिषु शक्तिकल्पनं कर्तव्यं नो चेत् आनन्त्यम् इत्यपि एकः क्लेशः अनन्तरं व्यभिचारोऽपि स्यात् कुतः इत्युक्ते एकस्यां व्यक्तौ शक्तिरुच्यते चेदपि अन्यस्यां व्यक्तौ सकलव्यक्तिषु शक्तिः कल्पयितुं न शक्या इति कृत्वा यस्यां व्यक्तौ शक्तिः न गृहीता गोपदवाच्या इयम् इति तत्रापि बोधः अस्ति इति कृत्वा कारणाभावेऽपि कार्योत्पत्तिः इति व्यभिचारः स्यात् शक्तिग्रहरूपकारणाभावेऽपि यतः तस्यां व्यक्तौ शक्तिग्रहः न कृतः व्यक्त्यन्तरे शक्तिग्रहः वर्तते अतः अनन्तव्यक्तिषु शक्तिकल्पनमेव कष्टम् अस्तु कतिपयव्यक्तिषु शक्तिः कल्प्यते चेत् व्यभिचारः अतः आनन्त्यव्यभिचाराभ्यां व्यक्तौ शक्तिः इति मास्तु जातौ शक्तिः इति स्वीक्रियताम् इति जातिशक्तिवादिनः वदन्ति किन्तु व्यक्तौ शक्तिश्चेत् तदानीं जातिः प्रकारतया भासते नाम गोत्वावच्छिन्ने गवि गोपद शक्तिः इति गोपदं शक्तम् इति वा किन्तु जातौ शक्तिः उच्यते चेत् गोत्वे शक्तिश्चेत् गोत्वत्वं प्रकारः अतः असमवेतत्वे सति निखिलगोसमवेतत्वं गोत्वत्वम् इति वक्तव्यम् यथा घटत्वत्वम् इत्यत्र घटेतरासमवेतत्वे सति निखिलघटसमवेतत्वं घटत्वत्वम् इति उच्यते तर्हि इदानीं गविशक्तिश्चेत् गोत्वं प्रकारतया भासते गोत्वे शक्तिश्चेत् गोत्वत्वं प्रकारतया भासते
गोत्वत्वं नाम ईदृशं गवेतरा समवेतत्वे सति निखिलगो समवेतत्वम् इति। अतः गवेतरस्यापि प्रवेशः अस्ति इति कृत्वा अत्र गौरवम्। अस्माकं मते तु सकलव्यक्तिष्वेव सकलगोव्यक्तिष्वेव शक्तिः कल्पनीया, किन्तु जातिशक्तिवादे तु सकलगवा अपेक्षया भिन्नाः ये पदार्थाः वर्तन्ते तेषामपि ज्ञानम् अपेक्षते। यतः गवेतर असमवेतत्वे सति निखिलगो समवेतत्वम् इति खलु उच्यते। अतः गवेतरस्यापि प्रवेशात् जातौ शक्तिः उच्यते चेदेव गौरवम् इति व्यक्तिवादिनः वदन्ति। किन्तु गोत्वत्वं नाम एवं तैः उच्यते, किन्तु आविद्यकः कश्चन पदार्थः इति अस्माभिस्तथा नोच्यते इति मीमांसकैः स्वीक्रियते। एवं जातौ शक्तिः इति मीमांसकाः वदन्ति, व्यक्तौ शक्तिः इति केचन नैयायिकाः वदन्ति। किन्तु व्याकरणानुरोधेन तु उभयं पदार्थः इति व्यवस्थाप्यते। न केवल व्यक्तौ शक्तिः न केवल जातौ शक्तिः, उभयोरुभयं पदार्थः इति निर्णेष्यते। तत् निर्णयार्थम् आदौ एवम् उपक्रमं कुर्वन्ति भाष्यकाराः। किं पुनराकृतिः पदार्थः आहोस्वित् द्रव्यम् उभयमित्याह। उभयं पदार्थः कथं ज्ञायते? उभयं पदार्थः उभयतः ह्याचार्येण सूत्राणि पठितानि। आकृतिं पदार्थं मत्वा जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इत्युच्यते। द्रव्यं पदार्थं मत्वा स्वरूपाणाम् एकशेष आरभ्यते। जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इत्युच्यते। भाष्यकाराः सर्वत्र एकस्मिन् इत्येव वदन्ति, यद्यपि द्व्येकयोः इत्यत्र द्वित्वैकत्वयोः इति व्याख्यायते, किन्तु भाष्यकाराः तु एकस्मिन् एकवचनं, द्वयोः द्विवचनं, बहुषु बहुवचनम् एवमेव व्यवह्रियते तैः भाष्यकारैः। भावप्रधाननिर्देशपरतया तु व्याख्यानं क्रियते, किन्तु अत्र तु यदि भावप्रधानतया व्याख्यानं भाष्यकारैः अभिमतं तर्हि त्वप्रत्ययम् उपयुज्यैव तैः प्रयोगः कर्तव्यः। सूत्रकारस्थले तु पुनः कथं तस्य परिवर्तनं न भवति, किन्तु द्वित्वैकत्वयोः इत्यर्थः भाष्यकृदभिप्रेतश्चेत् तर्हि तत्र तथा न्यासेन ते व्यवहर्तुं शक्नुवन्ति, किन्तु तथा व्यवहारः न क्रियते। एकस्मिन् इत्येव उभयथा ह्याचार्येण सूत्राणि पठितानि। आकृतिं पदार्थं मत्वा जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम्। द्रव्यं पदार्थं मत्वा स्वरूपाणाम्। व्यक्तिं पदार्थं मत्वा स्वरूपसूत्रम्। किमर्थम् इत्युक्ते प्रत्यर्थम् अर्थमर्थं प्रति प्रत्यर्थं शब्दनिवेशः इत्युच्यते। प्रत्यर्थं शब्दनिवेशः इत्युक्ते यथा विजातीयानि द्रव्याणि बोधयितुं पृथक् पृथक् शब्दः यथा अपेक्षते, नाम घटरूपमर्थं बोधयितुं घटशब्दः, पटरूपमर्थं बोधयितुं पटशब्दः अपेक्षते। तद्वत् विजातीयद्रव्यविषये प्रत्यर्थम् अर्थमर्थं बोधयितुं प्रत्यर्थं शब्दनिवेशः क्रियते चेत् सजातीयद्रव्येष्वपि नाम इममेकं घटं तमेकं घटम् इति तत्रापि प्रत्यर्थं शब्दनिवेशः इति कर्तव्यम्। अतः एकं घटं बोधयितुम् एकः घटशब्दः, अन्यं घटं बोधयितुम् अन्यः घटशब्दः, एवं तृतीयं घटं बोधयितुं तृतीयः घटशब्दः इति कृत्वा घट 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 जस् राम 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 जस् इति एवम् उच्यते। अतः प्रत्यर्थं शब्दनिवेशः इति तु अस्ति एव। विजातीयार्थबोधने तं शब्दं विना तदर्थस्य बोधः न भवति इति कृत्वा
अवश्यं तत्र घटपट इति शब्दौ अपेक्ष्यते घटपटौ बोधयितुं, किन्तु घटौ बोधयितुमपि तथा अपेक्ष्यते शब्दद्वयम्। एवञ्च घट घट औ अथवा राम राम औ इति तत्र एकस्य शेषः तेन सूत्रेण उच्यते। इत्युक्ते एकं घटरूपमर्थं बोधयितुम् एकः घटशब्दः, अन्यं घटं बोधयितुम् अन्यः घटशब्दः। अतः द्रव्यं पदार्थं मत्वा नाम व्यक्तिं पदार्थं मत्वा स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रम् आरब्धम्। एवञ्च जातिं पदार्थं मत्वापि सूत्रमस्ति, व्यक्तिं पदार्थं मत्वापि सूत्रकृतः सूत्रम् अस्ति। इति उभयथापि आचार्येण सूत्राणि पठितानि इति उक्तम्। सकलशास्त्रव्यवस्था एकतरपक्षाश्रयणे न सिद्ध्यति इति पक्षद्वयाश्रयणं प्रश्नपूर्वकं करोति किं पुनरिति। सकलशास्त्रव्यवस्था एकतरपक्षाश्रयणे न सिद्ध्यति, यतः केवल जातिपक्षे निर्वाहः न भवति, केवल व्यक्तिपक्षे निर्वाहः न भवति। अतः सकलशास्त्रव्यवस्था कदाचित् व्यक्तिं पदार्थं मत्वा सूत्रं प्रणीतम्, यथा तत्र जातिः इति स्वीक्रियते चेत् कदाचित् सजातीयस्थले एकशेषः अस्ति चेत् घटत्वजातिस्तु एका एव, अतः यावन्तो वा घटाः भवन्तु, आश्रयभूताः व्यक्तयः यावत्यः वा भवन्तु, किन्तु घटत्वं तु जातिरेका एव। तर्हि जातिपक्षाश्रयणे एकशेषः इति स्वीक्रियते चेत् क्लेशः नास्ति इव भाति, किन्तु तथा न। यतोहि कथञ्चित् एवमुच्यते चेदपि माता च पिता च पितरौ इत्युच्यते, तर्हि मातृशब्दः नाम एकशेषः इत्यनेन प्रकरणं यदि विवक्षणीयं तदानीं माता च पिता च पितरौ इत्यादिषु मातृत्वजातिरन्या पितृत्वजातिः अन्या। इदानीं जातिपक्षे निर्वाहः इति चेत् न भवति। किमर्थं न भवति इत्युक्ते जातिः समाना नास्ति। अतः स्वरूपसूत्रम् अथवा तत्प्रकरणे विद्यमानं सूत्रं पिता मात्रा सहोक्तौ पिता शिष्यते, मातृशब्देन सह प्रयोगे पितृशब्दः शिष्यते इत्युक्तम्। अतः जातिपक्षाश्रयणेन निर्वाहः न भवति इति कृत्वा स्वरूपसूत्रम् आरब्धव्यमेव इति। प्रत्याख्यानपक्षे तु स्वरूपसूत्रमपि प्रत्याख्यातम्। तस्मिन् पक्षे तु नाम अर्थमर्थं प्रति प्रत्यर्थम् इतिवत् अर्थौ अर्थौ प्रति प्रत्यर्थम्, अर्थान् अर्थान् प्रति प्रत्यर्थम् इति कृत्वा नाम अर्थौ अर्थौ प्रति प्रत्यर्थम् इति कृत्वा शब्दनिवेशः इति यदा उच्यते तदानीं घटद्वयरूप अर्थनिमित्तकतया अर्थौ प्रति एकः घटशब्दः प्रयुज्यते इति कृत्वा अर्थौ अर्थौ प्रति प्रत्यर्थम्, अर्थान् अर्थान् प्रति प्रत्यर्थम् इति कृत्वा शब्दनिवेशः एकस्य शब्दस्य निवेशः क्रियते इति। एवं तत्सूत्रं प्रत्याख्यातम्। तस्मिन् पक्षे तु स्वरूपसूत्रं प्रत्याख्यातम् इति पक्षे तु कथञ्चित् विजातीयानां यत्र एकशेषः उच्यते तत्रापि माता अपि नाम पिता मात्रा इत्यनेन पितरौ इति उच्यते। तस्मिन् सन्दर्भे माता अपि
मातर्यपि पितृत्वजातिः आरोप्यते। नाम माता अपि पितृत्वेनैव भासते एकशेषमहिम्ना। अतः तत्र जात्याख्यायाम् इत्यनेन जातिपक्षाश्रयेण निर्वाहः भवति इति कृत्वा पितरौ इति लभ्यते। एवञ्च नाम कस्य प्रयोगः कर्तव्यः इत्येतदर्थं तदपेक्षते चेदपि, नाम मातरौ इति वा पितरौ इति वा इति चेत् पितरौ इत्येतदर्थं तु तदपेक्षते, किन्तु अर्थमर्थं प्रति बोधयितुम् इति न। कस्य शेषः इत्येतदर्थं तु तदपेक्षते इति एवं स्वरूपसूत्रं प्रत्याख्यातम् इति तु अन्यत्, किन्तु प्रक्रियादशायां सौकर्यं तु भवति स्वरूपाणाम् एकशेष एकविभक्तौ इति। अतः जातिं पदार्थं मत्वा जात्याख्यायामिति सूत्रं, व्यक्तिं पदार्थं मत्वा स्वरूपसूत्रं च प्रणीतम्। सकलशास्त्रव्यवस्था एकत्रपक्षाश्रयणे न सिद्ध्यति इत्युक्ते सुलभतया न सिद्ध्यति इत्याशयः। कथञ्चित् प्रत्याख्याननये सिद्ध्यति इत्यन्यत्। अतः पक्षद्वयाश्रयणं प्रश्नपूर्वकं करोति किं पुनरिति इति। आकृतिपक्षे केवले आश्रीयमाणे सकृद्गतौ विप्रतिषेधे इत्यादि नोपपद्यते। केवलः आकृतिपक्षः आश्रीयते चेत् इत्युक्ते व्यक्तिपक्षः नाश्रीयते चेत्। केवलशब्दस्य असहायः इत्यर्थः। असहायः इत्युक्ते सजातीयद्वितीयाभावः इति। किन्तु केवलव्यक्तिपक्षः इत्युक्ते, केवल आकृतिपक्षः इत्युक्ते अयं पक्षः ससहायः कदा भवति इत्युक्ते व्यक्तिपक्षे आश्रयमाणे। किन्तु सजातीयत्वं कथम्? अतः कदाचित् विजातीयेनापि साहाय्यम् उच्यते। अस्य गौः सहायेन भवितव्यम् इत्युक्ते गौरेव आनीयते, न अश्वः न गर्दभः इति उक्तम् यद्यपि भाष्ये, किन्तु क्वचित् स्थले एवं विजातीयेनापि साहाय्यम् अङ्गीकर्तव्यम्। अस्तु, केवले आश्रीयमाणे आकृतिपक्षे, केवले जातिपक्षे आश्रीयमाणे तदानीं सकृद्गतौ विप्रतिषेधे इत्यादि नोपपद्यते। सकृद्गतौ विप्रतिषेधे यद् बाधितं तद् बाधितमेव इति उच्यते। ततो इदानीं केवल आकृतिपक्षः उच्यते चेत् तदानीं नोपपद्यते। किमर्थं नोपपद्यते इत्युक्ते सकृद्गतौ उभयोः युगपत् प्रसङ्गे यद् बाधितं तद् बाधितमेव इत्युच्यते, किन्तु तज्जात्याश्रय एकव्यक्तिविषयकतया बाधः उच्यते चेदपि तज्जात्याश्रय अन्यव्यक्तिविषयकतया तु बाधः न भवति। अतः यद् बाधितं तद् बाधितमेव इति कथं भवति? जातिपक्षे तज्जात्याश्रिताः यावन्तः आश्रयाः वर्तन्ते तत्र सर्वत्रापि बाधस्तु नास्ति, जात्यवच्छेदेन बाधः नास्ति। अतः क्वचित् एकस्यां व्यक्तौ बाधः अस्ति चेदपि व्यक्त्यन्तरे बाधः इति न सङ्गच्छते। अतः तन्न सङ्गच्छते। केवलेऽपि व्यक्तिपक्षे पुनः प्रसङ्गविज्ञानात् इति न घटते, न घटेत। एवं केवलव्यक्तिपक्षः आश्रीयते चेत् जातिम् अनन्तर्भाव्य तदानीम् एतत् पुनः प्रसङ्गविज्ञानात् सिद्धम् इति न भवति। किमर्थम् इत्युक्ते व्यक्तिपक्षे तत्तद् लक्ष्यं संस्कर्तुम् उपात्तम् उपप्लुतम् अथवा आवृत्तं यत् सूत्रं भवति तत्
तस्य सूत्रस्य लक्ष्यम् एकमेव। उदाहरणार्थं यथा रामाय रामाभ्यां रामेषु इत्यत्र रामभ्याम् इत्यत्र सुपिच इत्यनेन दीर्घः क्रियते, किन्तु एतद् लक्ष्यं संस्कर्तुम् अत्र सुपिच इत्यस्य आवृत्तिः कर्तव्या। प्रतिलक्ष्यं लक्षणोपप्लवः इति वक्तव्यम्। तत् एकेन व्यक्तिपक्षेपि एवं लक्षणानाम् उपप्लवः वक्तव्यः, लक्षणानाम् उपप्लुतिः। नो चेत् केवल व्यक्तिपक्षः इत्युक्ते सुपिच इति दीर्घः क्वचित् एकस्यां व्यक्तावेव प्रवर्तेत, व्यक्त्यन्तरे न स्यात्। अतः प्रतिलक्ष्यं लक्षणोपप्लवः इति उच्यते। सजातीयद्वितीयस्यापि आवृत्तिः वा तथा पुनरुच्चारणं वा अथवा तन्त्रं वा तथा किमपि कर्तव्यम्। यथा क्वचित् चित्रे नाम रोबो इति सजातीयम् एव पदार्थं सृजति तत् यन्त्रम्। अतः एकः यथा वर्तते रोबो इति पदवाच्यः पदबोध्यो वा, तत्सदृशाः एव बहवः तत्र निष्पद्यन्ते। तद्वत् एकस्मात् इको एणचि इति सूत्रात् तत्सदृशानि बहूनि यावन्ति लक्ष्याणि वर्तन्ते तावन्ति इको एणचि इति सूत्राणि उपप्लवन्ते इति वक्तव्यम्। इदानीं रामाभ्याम् इत्यत्र मया उच्यमान रामाभ्याम् इत्येतद् लक्ष्यं संस्कर्तुम् अत्र सुपिच इति यत् सूत्रम् उपप्लुतं, नाम पुनः नूतनतया संसृष्टं, तस्य सूत्रस्य व्यक्तिपक्षे मया उच्यमान रामाभ्याम् इत्येव लक्ष्यं भवति, अन्यत् लक्ष्यं न भवति। अनन्तरं रामेषु इत्यत्र बहुवचने झल्येत् इति एत्वं प्रवृत्तम्। रामेभ्यः इत्यत्र उभयं प्राप्नोति, तत्र एवं परत्वात् इदं सूत्रम् इति वक्तव्यम्। इदानीम् इदमेव वक्तुं न शक्यते। किमर्थम् इत्युक्ते रामाभ्याम् इत्यत्र उपप्लुतं सुपिच इति सूत्रमन्यत्, रामेभ्यः इत्यत्र संस्कर्तुम् उपप्लुतं तत् सूत्रमन्यत्। अतः तस्याः व्यक्तेः लक्ष्यम् अन्यत्, नाम रामेभ्यः इत्यत्र सुपिच इत्यनेन यः दीर्घः प्राप्नोति तस्य लक्ष्यम् अन्यत्, एवं रामाभ्याम् इत्यत्र सुपिच इति यः दीर्घः तत्र सुपिच इत्यस्य लक्ष्यम् अन्यत्। इदानीमपि यूस् अण्ड् थ्रो इति उच्यते खलु, तद्वत् आवृत्तस्य उपप्लुतस्य सूत्रस्य तद् एकमेव लक्ष्यं भवति। अनन्तरं तत् सजातीयलक्ष्यान्तरं संस्कर्तुं सूत्रम् उपप्लुतं चेदपि तस्याः पूर्वसूत्रव्यक्तेः एतत् व्यक्ति लक्ष्यं न भवति। अतः एकैकं लक्ष्यं संस्कर्तुम् एकैकं सूत्रं पुनः पुनः उपप्लवते इति उच्यते चेत् तदानीं पुनः प्रसङ्गविज्ञानात् इति पुनः प्रसङ्गः एव न भवति। पुनः प्रसङ्ग यतः लक्ष्यभेदात् तदन्यत् इदमन्यत्। रामाभ्याम् इत्येतत् सूत्रम् इत्येतत् लक्ष्यसंस्कारार्थम् उपप्लुतं सुपिच इति सूत्रमन्यत्, रामेभ्यः इत्यत्र दीर्घः प्राप्नोति इति यद् सूत्रं वर्तते तत् अन्यत्। अतः तस्यैव अन्यत्र चरितार्थयोः द्वयोः शास्त्रयोः एकत्र समावेशः इति तस्यैव समावेशः वक्तव्यः, किन्तु इदानीं तदेव वक्तुं न शक्यते। अतः एतत् विप्रतिषेधविचारः कर्तुं न शक्यते। अनन्तरं पुनः प्रसङ्गः इत्युक्ते पुनः प्रसङ्गः अपि न भवति। किमर्थम्? एकैकस्य सूत्रस्य एकैकमात्र लक्ष्य उद्देश्यकत्वात्।
एकैकलक्ष्य उद्देश्येनैव तत् सूत्रं प्रवृत्तम्। एकमेव लक्ष्यं संस्कर्तुम्। अतः केवलेऽपि व्यक्तिपक्षे पुनः प्रसङ्गविज्ञानात् इत्यादि न घटेत। तस्मात् लक्ष्यसिद्धये क्वचित् प्रदेशे कश्चित् पक्षः परिगृह्यते। आकडारादि भवदसंज्ञादिविषये तु यथोद्देशपक्ष एव इत्युक्तम्। यद्यपि वस्तुतः सर्वाणि लक्ष्याणि पक्षद्वये संगमनीयानि भवन्ति। केवलं व्यक्तिपक्षे वा केवलं जातिपक्षे वा निर्वाहः न भवति, किन्तु पुनः प्रसङ्गविज्ञानात् इति किन्तु जातिपक्षः व्यक्तिपक्षः इति पक्षद्वयमपि आश्रयणीयमेव भवति। तत्र जातिवादिनः आहुः जातिरेव शब्देन प्रतिपाद्यते। जातिवादिनः मीमांसकाः ते वदन्ति एवं व्यक्तीनाम् आनन्त्यात् सम्बन्धग्रह असम्भवात् व्यक्तीनाम् आनन्त्यं वर्तते। यतः व्यक्तयः घटत्व जात्याश्रयाः यावत्यः व्यक्तयः वर्तन्ते ताः व्यक्तयः अनन्ताः वर्तन्ते। कदाचित् इदानीम् अत्र वर्तमानकाले भूमण्डले यावन्तः घटाः वर्तन्ते तत्र सर्वत्रापि तावतीषु घटव्यक्तिषु प्रत्येकं पृथक् पृथक् शक्तिः इति उच्यते चेदपि भूतकालेऽपि घटाः आसन्, एवं भविष्यत्कालेऽपि घटाः भविष्यन्ति। अतः तत्र पुनः एवं ताः अपि व्यक्तयः इदानीं ग्रहीतुं न शक्याः। अतः व्यक्तीनाम् आनन्त्यात् सम्बन्धः न भवति इति। सा च जातिः सर्वव्यक्तिषु एकाकारप्रत्ययदर्शनात् अस्ति इत्यवसर्यते। सा च जातिः सर्वास्वपि व्यक्तिषु समानाकारप्रत्ययः अस्ति इति कृत्वा अस्ति इत्यवसीयते। यतः जातिः अस्ति इति कथं ज्ञायते इति चेत् सर्वासु व्यक्तिषु एकाकारतया, नाम प्रथमायां गवि अपि गोत्वं, द्वितीयस्यां गवि अपि गोत्वं, तृतीयस्यामपि गवि गोत्वम् इति कृत्वा सर्वासु व्यक्तिषु व्यक्तयः भिद्यन्ते चेदपि सर्वासु व्यक्तिषु गोत्वं न भेद्यते। एकाकारतया एव भवति, एकाकारतया एव भासते इति। एवञ्च व्यक्तिषु सा च जातिः सर्वव्यक्तिषु एकाकारप्रत्ययदर्शनात् अस्ति इत्यवसीयते। एकाकारप्रत्ययः वर्तते सर्वासु व्यक्तिषु, भिन्नेष्वभिन्नम् इत्येव उक्तम्। नाम घटाः भिन्नभिन्नाः वर्तन्ते चेदपि घटत्वं न भिद्यते। अतः एकाकारप्रत्ययदर्शनात् अस्ति इत्यवसीयते। सा च जातिः अवसीयते। तत्र गवादयः शब्दाः भिन्नद्रव्यसमवेतां जातिम् अभिदधति। गवादयः शब्दाः ये वर्तन्ते भिन्नद्रव्यसमवेतां, भिन्नभिन्नानि द्रव्याणि इत्युक्ते गोत्वस्य आश्रयभूतं द्रव्यं बहुविधं वर्तते, नाम बहुसंख्याकं वर्तते। अतः गावः यावन्तः वा भवन्तु, किन्तु तावतां सर्वेषामपि गवाम् एतत् सम्बन्धितया जातिरस्ति अस्ति इति कृत्वा व्यक्तिषु भिन्नद्रव्यसमवेतां जातिम् अभिदधति। गोशब्दः गोपदवाच्याः यावत्यः गावः वर्तन्ते, अथवा गोपदवाच्याः इति मा भवतु, यावत्यः गावः वर्तन्ते तावतीषु तावत्सु द्रव्येषु
अथवा तावतीषु व्यक्तिषु गोव्यक्तिषु यद् गोत्वम् इति समानाकारतया अस्ति तां जातिं गोत्वरूपां जातिं गवादयशब्दाः अभिदधति। नाम गोशब्दः तथा जातिं बोधयति, सर्वव्यक्तिषु अनुगततया विद्यमानं जातिं बोधयति इति गोशब्दः। एवमेव आदिपदेन भिन्ना भिन्नाः शब्दाः गृह्यन्ते चेत् तत्रापि भिन्न भिन्न जातयः ग्राह्याः। किन्तु अत्र भिन्नद्रव्यसमवेताम् इत्यनेन अनेकानुगतत्वम् उच्यते। भिन्नद्रव्यसमवेताम् भिन्नद्रव्यम् इत्यत्रापि विजातीयभिन्नद्रव्यं विजातीयेन सह भेदः न ग्राह्यः, किन्तु सजातीय भिन्ने द्रव्ये इति तात्पर्यम्। सजातीयेन धर्मेण भिन्ने द्रव्ये एवञ्च भिन्नद्रव्यसमवेतां जातिम् अभिदधति। तस्यां प्रतीतायां तदावेशात् तदवच्छिन्नं द्रव्यं प्रतीयते। तस्यां जातौ प्रतीतायाम् आदौ सा जातिः प्रतीयते चेत्, यतः समवायेन जातिः तत्र वर्तते, भिन्नद्रव्यसमवेतां जातिम् अभिदधति इत्युक्तम्। अतः तस्यां प्रतीतायां तदावेशात् तस्याः जातेः आश्रयभूत द्रव्यं प्रतीयते। तदावेशात् इत्यनेन तदाश्रयत्वात्। शुक्लादेश शब्दः गुणसमवेतां जातिम् आचक्षते। यद्यपि गुणे शुक्लादयः पुंसि गुणलिङ्गास्तु तद्वति इत्यस्ति। गुणे शुक्लादयः पुंसि गुणलिङ्गास्तु तद्वति इत्यस्ति, किन्तु इदानीं जातिपक्षे शुक्लादेश शब्दाः शुक्लः पटः इत्यत्र शुक्लः पटः इति नाम द्रव्यं बोधयति अयं शब्दः इति यदा उच्यते तदानीं तत्र विद्यमान शुक्लत्वरूपम् अर्थं बोधयति। नाम शुक्लत्वे शुक्लशब्दस्य शक्तिः। तर्हि शुक्ले यत् शुक्लत्वम् अस्ति, शुक्ले पटे यत् शुक्लत्वम् अस्ति, तादृशमर्थं बोधयन् शुक्लशब्दः प्रवर्तते। इत्युक्ते शुक्लादिशब्दानां शुक्लत्वे शक्तिः इति। अतः अत्रापि जातिरेव अस्ति। पूर्वम् अस्माभिः चिन्तितं गुणे शुक्लादयः पुंसि इति शुक्लः नाम वैट् कलर् इत्यर्थः यदा बोध्यते तदानीमपि शुक्लत्वे शक्तिः इति चेत् शुक्लत्वं जातिः इत्युक्तं पूर्वं। किन्तु वैट् कलर्ड शुक्लः पटः इति यदा उच्यते तदानीं शुक्लत्वम् इत्युक्ते शुक्लशब्देन पटः बोध्यते, किन्तु शुक्लत्वम् इत्युक्ते गुणः इति पूर्वमुक्तम्। इदानीं तु किमुच्यते इत्युक्ते उभयत्रापि शुक्लत्वजातावेव शक्तिः इति। शुक्लादिषु शब्देषु शुक्लत्वजातावेव शक्तिः। यथा गोशब्दस्य गोत्वजातौ शक्तिः, तद्वत् अत्र शुक्लादिशब्देषु अपि शुक्लत्वजातौ शक्तिः। शुक्लादेश शब्दाः गुणसमवेतां जातिम् आचक्षते। गुणे तु तत्सम्बन्धात् प्रत्ययः। यदा गुणः उच्यते तदानीं जातिसम्बन्धात् प्रत्ययः। द्रव्ये संबंधी संबंधात्, द्रव्ये संबंधी संबंधात् इत्युक्ते कः आशयः? शुक्लः पटः इत्यत्र शुक्लशब्दः यदा द्रव्यं बोधयति तदानीं तत्र संबंधी संबंधात् इत्युक्ते शुक्लपटे प्रथमतः संबंधी शुक्लगुणः तत्संबंधी शुक्लत्वजाति। अतः पटः यः वर्तते शुक्लः पटः इत्यत्र तत्र प्रथमतः संबंधी शुक्लत्व
त्वं नाम गुणः, तत्सम्बन्धी जाति, सम्बन्धिनी जातिः। एवञ्च गुणं बोधयतु गुणिनं वा बोधयतु, तथापि शुक्लत्वजातावेव शक्तिः। कथम् इत्युक्ते यदि शुक्लः वर्णः, शुक्लः पटः इत्यनुक्त्वा शुक्लः वर्णः इति यदि उच्यते, तदानीं तु शुक्लत्वं प्रकारतया भासते, नाम वर्णः प्रकारतया भासते, अत्र चिन्ता नास्ति। नाम यथा गोशब्दे गोशब्दः गोत्वे शक्तः, तद्वत् वैट् कलर् इत्यर्थे शुक्लः इति यदा शब्दः प्रयुज्यते, तदानीं शुक्लत्वे नाम तत् शुक्लत्वं जातिरेव भवति। किन्तु वैट् कलर्ड् इति शुक्लः पटः इति यदा उच्यते, तदानीं तु शुक्लशब्दः पटे प्रयुज्यते चेत् तत्र पटे शुक्लगुणः आदौ सम्बन्धी, तत्र सम्बन्धिनी शुक्लत्वं जातिः। अतः गुणप्रवृत्तिनिमित्तकतया वा प्रवर्तिताम्, अर्थात् गुणे शुक्लादयः पुंसि इति वा भवतु, अथवा गुणिलिङ्गास्तु तद्वति इति वा भवतु, गुणे शुक्लादयः पुंसि इति यदा उच्यते तदानीं साक्षात् सम्बन्धः, यथा गोत्वस्थलं तद्वत् अत्रापि शुक्लत्वं जातिः। अथवा गुणिनि यदि प्रयोगः क्रियते तदानीमपि सम्बन्धिसम्बन्धात् प्रत्ययः, सम्बन्धिसम्बन्धः वर्तते। अतः शुक्लादयशब्दाः अपि जातिमेव आचक्षते। गुणे तु तत्सम्बन्धात् प्रत्ययः, द्रव्ये सम्बन्धिसम्बन्धात्। एवञ्च नाम सर्वेषां जातिप्रवृत्तिनिमित्तकत्वम् आनीयते। इदानीं गुणप्रवृत्तिनिमित्तकाः ये शब्दाः वर्तन्ते तत्रापि जातिप्रवृत्तिनिमित्तकत्वम् इदानीं व्यवस्थाप्यमानमस्ति। एवमेव संज्ञाशब्दानामपि उत्पत्तिप्रभृति आविनाशात् पिण्डस्य कौमार यौवनाद्यवस्थाभेदेपि स एवायम् इति प्रत्यभिन्न इति अभिन्नप्रत्ययनिमित्ता डित्थत्वादिका जातिर्वाच्य। संज्ञाशब्दानामपि उत्पत्तिप्रभृति आविनाशात्, नाम यावद्द्रव्यभावित्वम् इति उच्यते। यावद्द्रव्यभावित्वम् इत्यत्रापि कश्चित् क्लेशः अस्ति। यावद्द्रव्यभावित्वम् इत्युक्ते उत्पत्ति अनन्तरमेव संज्ञा न क्रियते। पूर्वमुक्तं खलु दशम्यां पुत्रस्य दशम्युत्तर कालं जातस्य पुत्रस्य नाम कुरुते, तर्हि तत्र उत्पत्तिप्रभृति आविनाशात् इति इदं कथञ्चित् उपपादनीयम्। उत्पत्तिप्रभृति नाम इति तु नास्ति। अनन्तरं कदाचित् कस्यचित् नाम्नः विपरिणामः भवति चेत् तथापि तत्र यावद्द्रव्यभावित्वम् इति एकं लक्षणम् उक्तं, जातिलक्षणं। यावद्द्रव्यभाविनी जातिः। यावत्पर्यन्तं द्रव्यं भवति तत्र सर्वत्र बाल्यावस्थायां वा कौमारावस्थायां वा यौवनावस्थायां वा वार्धकावस्थायां वा अवस्थाः भिन्नभिन्नाः भवन्ति चेदपि तासु सर्वास्वपि अवस्थासु अयं चैत्रः, अयं मैत्रः, अयं देवदत्तः इति प्रत्यभिज्ञा तु अस्ति, सोऽयमेव। अतः प्रत्यभिज्ञा नाम अवस्थाभेदास्तु सन्ति चेदपि सोऽयम् इति प्रत्यभिज्ञा अस्ति इति कृत्वा तत्रापि अभिन्नप्रत्ययनिमित्ता डित्थत्वादिका जातिर्वाच्या। एतादृश अभेदः येन निमित्तेन भवति तस्मिन् अर्थे नाम तस्यां जातौ शक्तिः, अतः डित्थत्वं जातिः इति उच्यते। सर्वास्वपि संज्ञासु एवमेव समन्वयः कर्तव्यः। यावद्द्रव्यभावित्वम् अस्ति एव इति।
क्रियास्वपि जातिर्विद्यते सैव धातुवाच्या। क्रियास्वपि नाम व्यक्तिपक्षे समन्वयः उच्यते। जातिमन्ये क्रियामाहुरनेकव्यक्तिवर्तिनीम् इत्यपि उक्तम्। अतः क्रियास्वपि जातिर्विद्यते सैव धातुवाच्या। यतः क्रियायामपि एकस्याः क्रियायाः नाशः भवति चेदपि एकस्याः क्रियाव्यक्तेः नाशश्चेदपि व्यक्त्यन्तरे पुनः सा क्रिया उपलभ्यते। अतः क्रियायाः अपि नित्यत्वं वक्तुं शक्यते। नित्यत्वं वक्तुं शक्यते चेत् तत्र जातिशब्दः व्यवहर्तुं शक्यते। यतः उत्पन्नविनष्टक्रिया इति उच्यते। उत्पन्नविनष्टक्रिया इति चेत् क्रियायाः क्षणिकत्वम् इत्यपि अस्ति। तर्हि तस्याः क्रियायाः नित्यत्वं कथं भवति इत्युक्ते प्रवाहनित्यता इत्येव वक्तव्यम्। अथवा क्रिया उत्पन्ना क्रिया नष्टा इत्युक्ते वस्तुतस्तु क्रिया नित्या एव वर्तते, किन्तु तस्य साधनसम्बन्धस्तु कदाचित् भवति कदाचित् न भवति। अतः साधनेन सह सम्बन्धः तदभावाभ्यां क्रियायां तत् उच्यते क्रिया उत्पन्ना क्रिया विनष्टा इति। वस्तुतः क्रिया तो सर्वदा नित्या एव, किन्तु तस्याः क्रियायाः अभिव्यक्तिः साधनेन सह कारकेण सह सम्बन्धः यदा भवति तदानीं स्फुटतया भासते। अतः कारकेण सह सम्बन्ध तदभावाभ्याम् अयं व्यवहारः उच्यते उत्पन्ना क्रिया विनष्टा क्रिया इति। वस्तुतः सर्वत्र क्रिया तो नित्या एव इति। क्रियास्वपि जातिर्विद्यते सैव धातुवाच्। पठति पठतः पठन्ति इत्यादेः अभिन्नप्रत्ययस्य सद्भावात् तन्निमित्तजात्यभ्युपगमः। पठति पठतः पठन्ति इत्यादेः अभिन्नप्रत्ययः वर्तते। यद्यपि चैत्रः पठति चैत्रौ पठतः चैत्राः पठन्ति इति उच्यते चेत् अपि प्रयोगभेदेन तत्र क्रिया तु तिरोहितभेदा एव क्रिया तिङन्तेन बोध्यते। अतः तिरोहितभेदः भेदा क्रिया इत्युक्ते तिरोहितभेदक्रिया कथं प्रतिपत्तव्या इति चेत् चैत्रकर्तृकक्रिया सा अन्या, मैत्रकर्तृकक्रिया सा अन्या, एवं इतरकर्तृकक्रिया अन्या चेदपि वस्तुतः इमं भेदं वक्तुं धातुः समर्थः न भवति। धातोः परिमितं सामर्थ्यं वर्तते। किं तत् सामर्थ्यम् इत्युक्ते यद्यपि भेदः अस्ति चेदपि तं भेदम् अयं धातुः वक्तुं न शक्नोति। निवृत्तभेदा एव इति। अत्र वास्तविकः अर्थः कः इति नोच्यते। शब्देन नाम धातुरूपेण शब्देन कः अर्थः बोध्यते इत्येव विविच्यते। यावन्तः व्यापारभेदाः वर्तन्ते तान् भेदान् सङ्कलय्य वशीकृत्य तथा भेदविशिष्टां क्रियां धातुर्न वदति। तिरोहितभेदामेव क्रियां धातुः वदति। एवं च इदानीं किमस्ति तथापि पठति इत्यत्रापि पठनक्रिया, पठतः इत्यत्रापि पठनक्रिया, पठन्ति इत्यत्रापि पठनक्रिया। एवं च सर्वत्रापि अनुगतरूपेण अभिन्नस्य प्रत्ययस्य दर्शनेन पाठानुकूलो व्यापारः, तत्रापि पाठानुकूलो व्यापारः, तृतीये पठन्ति इत्यत्रापि पाठानुकूल व्यापारः एव अस्ति इति कृत्वा अनुगतप्रतीत्या तत्रापि तन्निमित्ता काचित् जातिः इत्युक्ते अभेदप्रत्यय निमित्तभूता काचित् जातिः तत्रापि स्वीकर्तव्या। अतः अभिन्नस्य प्रत्ययस्य सद्भावात् प्रत्ययः नाम ज्ञानम्। एवं च अभिन्नस्य प्रत्ययस्य अभिन्नस्य ज्ञानस्य सद्भावात् तन्निमित्त जातिः स्वीकर्तव्या। एतादृश अभेदज्ञानबोधक जातिः काचित् अस्ति इति वक्तव्यम्। व्यक्तिवादिनस्त्वाहुः शब्दस्य व्यक्तिरेव अभिधेया। शब्देन व्यक्तिरेव वाच्या भवतु। जातेस्तु उपलक्षणभावेन आश्रयणात्
आनन्त्यादिदोषः अनवकाशः। शब्दस्य व्यक्तिरेव अभिधेया नाम वाच्या भवतु, किन्तु शुद्धायाः केवलायाः तस्याः व्यक्तेः एव वाच्यात्वम् इति न, किन्तु जातिस्तु उपलक्षणभावेन आश्रियते। इत्युक्ते एतत् गोत्वजात्युपलक्षित व्यक्तौ गोपदस्य शक्तिः, घटत्वजात्युपलक्षित घटव्यक्तौ घटशब्दस्य शक्तिः। एवञ्च जातेः उपलक्षणभावेन आश्रयणमस्ति इति कृत्वा आनन्त्यादिदोषः न भवति इति, नाम व्यभिचाररूपदोषः नास्ति इति। तत्र किमुक्तम्? एकस्यां व्यक्तौ शक्तिः इत्युक्ते शुद्धायां तस्यां निरवच्छिन्नायां यत्किञ्चित् धर्म अनवच्छिन्नायां तस्यां व्यक्तौ शक्तिः इति न तात्पर्यं, किन्तु गोपदस्य गोत्वावच्छिन्नायां गोव्यक्तौ शक्तिः इति उच्यते। अतः अथवा गोत्वजात्युपलक्षितायां गोव्यक्तौ शक्तिः इति वक्तव्यम्। अतः जातिः अपि उपलक्षणभावेन आश्रयते। केवलः घटः इत्युक्ते कश्चित् पदार्थः इति तथा अर्थः न, किन्तु घटत्वजात्युपलक्षित गोव्यक्त घटव्यक्तौ घटपदस्य शक्तिः इत्यादिरीत्या अर्थः अस्माभिः अवगन्तव्यः। आकृतिपक्षे इति तत्र उद्देश्यतावच्छेदक जात्याक्रान्ते क्वचित् चरितार्थयोः सत्प्रतिपक्षन्यायेन विरोधस्थले उभयोरप्यप्राप्तौ विप्रतिषेधे परम् इति विध्यर्थम्। जातिपक्षे एतत् किमर्थं न सङ्गच्छते इति सकृद्गतौ विप्रतिषेधे बाधितम् इत्यादि। किमर्थम् इति चेत् उद्देश्यतावच्छेदकजात्याक्रान्ते क्वचित् चरितार्थयोः रामाभ्याम् इत्यादिषु एव सुपिचा इति दीर्घः, एवमेव रामेषु इत्यत्र बहुवचनं चेत् रामेभ्यः इत्यत्र तदुच्यते। तत्र उद्देश्यतावच्छेदकाक्रान्ते क्वचित् चरितार्थयोः रामाभ्यां रामेषु इत्यत्र चरितार्थयोः तयोः सुपिचा इति एवं बहुवचने झल्येत् इति द्वयोः सत्प्रतिपक्षन्यायेन विरोधस्थले सत्प्रतिपक्षन्यायः इत्युक्ते यत्र साध्याभावसाधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः इति उच्यते। सत्प्रतिपक्षन्यायेन इत्युक्ते कोऽर्थः इत्युक्ते तदानीं प्रतिबन्धः भवति। उभयोः परस्पर विरोधि स्थलं भवति चेत् तदानीं प्रतिबन्धः भवति। प्रतिबन्धः कथं भवति इत्युक्ते एतद् विरुद्धतया यदि अन्यः अपि कश्चित् विषयः उच्यते चेत्, नाम शब्दः नित्यः इति उच्यते चेत्, शब्दः अनित्यः इति उच्यते चेत्, तदानीम् अत्र शब्दस्य नित्यत्वम् अनित्यत्वं वा इति उभयमस्ति चेत् तदानीं बोधः न भवति। नाम नित्यत्वमेव इति वक्तुं न शक्यते अथवा अनित्यत्वमेव इत्यपि वक्तुं न शक्यते। तत्र पुनः अनुकूलतर्कादयः वक्तव्याः भवन्ति। एवञ्च सत्प्रतिपक्षन्यायेन परस्परविरोधः अस्ति चेत् तदानीं बोधः अनुभवसिद्धः न भवति। तद्वद् अत्रापि विरोधस्थले उभयोरप्यप्राप्तौ तदानीम् उभयोः अपि अप्राप्तिरस्ति। किमर्थम् इति चेत् उभयोः चारितार्थ्यम् अन्यत्र अस्ति चेदपि अत्र नाम रामेभ्यः इत्यत्र इदमेव कर्तव्यम् इत्यत्र विनिगमनं किमपि नास्ति। अतः उभयोरपि अप्राप्तिः। तदानीं विप्रतिषेधे परं कार्यम्, अप्राप्तौ विधिर्भवति। अतः विप्रतिषेधे परं कार्यम् इत्यनेन विध्यर्थत्वम् इति उच्यते।
न तु नियमार्थम् इति सकृद्गतौ इति न सिद्ध्यति। तदानीं विध्यर्थत्वं यदा उच्यते तदा सकृद्गतौ विपरीतषेधे यद् बाधितं तद् बाधितमेव इति न सिद्ध्यति। किमर्थं न सिद्ध्यति इत्युक्ते नियमः न भवति इति। विपरीतषेधे परं कार्यम् इति यदा विध्यर्थं भवति तदानीं नियमार्थता तस्य वक्तुं न शक्यते। व्यक्तौ तु विषययोरपि शास्त्रयोः अचरितार्थ्यात् पर्यायेण उभयप्राप्तौ नियमार्थं तत् इति पुनःप्रसंगेन इत्यादि न सिद्ध्यति। व्यक्तिपक्षे व्यक्तौ तु इत्युक्ते व्यक्तिपक्षे समाश्रयमाणे तत्तद्व्यक्तिविषययोः उभयोः शास्त्रयोः आचारितार्थ्यात् इत्युक्ते रामाभ्याम् इति मया उच्यमान उदाहरणे एतल्लक्ष्ये सुपिचा इति सूत्रं चेत्यार्थं चेदपि रामेभ्यः इत्यत्र मया उच्यमान उदाहरणे तत्र सुपिचा इति दीर्घस्य चारितार्थ्यम् इति वक्तुं न शक्यते। किमर्थं व्यक्तिपक्षे केवलम् एकैकमेव लक्ष्यं भवति। अतः तस्य सूत्रस्य अत्र चारितार्थ्यम् इति वक्तुं न शक्यते। किमर्थं तत् सूत्रं तल्लक्ष्यं प्रति उपप्लुतम्। अतः तस्य तत्रैव विनियोगः। नाम पूर्वं मया उक्त रामाभ्याम् इत्येतदर्थं तत्र सुपिचा इति दीर्घः उपप्लुतः। नाम सुपिचा इति सूत्रम् उपप्लुतम्। अतः तस्य सूत्रस्य तदेव लक्ष्यम्। अतः तज्जातं समाप्तम्। इदानीं रामेभ्यः इत्यत्र यत् सुपिचा इति प्राप्नोति एवं बहुवचनविसर्जयत् इति प्राप्नोति इति उच्यते खलु। इदं च उपप्लुतं सुपिचा इति सूत्रं तु अन्यत्। अतः एतस्य सूत्रस्य चारितार्थ्यं नास्ति। पूर्वम् उपप्लुतस्य सुपिचा इत्यस्य रामाभ्याम् इत्यत्र चारितार्थ्यम् अस्ति चेदपि इदानीम् उपप्लुतस्य सुपिचा इति सूत्रस्य नाम रामेभ्यः इत्यत्र आपादनार्थम् उपप्लुतस्य सुपिचा इति सूत्रस्य चारितार्थ्यं नास्ति। अतः अत्र शास्त्रयोः अचारितार्थ्यात् इति उच्यते। तदानीं किं भवति इत्युक्ते पर्यायेण प्राप्नोति। पर्यायेण उभयोः प्राप्तौ तदानीं नियमार्थं तत् इति पुनःप्रसङ्गविज्ञानात् इत्यादि न सिद्ध्यति। तद् नियमार्थमेव भवति इति यदा उच्यते तदानीं पुनःप्रसङ्गः कथं भवति। अतः तदपि न सिद्ध्यति इति। इदं च इदं च विप्रतिषेधसूत्रे दोषयिष्यते इति। पुनःप्रसङ्गविज्ञानात् इत्यादि न सिद्ध्यति इत्युक्ते व्यक्तिपक्षे सर्वं सूत्रं लक्ष्यं व्याप्नोति, जातिपक्षे न व्याप्नोति। अतः इति आशयः कयटेन प्रतीयते। किन्तु एकत्र पक्षे एव तद् सकलव्यक्तिविषयकता, अन्यपक्षे तु सकलव्यक्तिविषयकता वक्तुं न शक्यते इति यदुच्यते तत्र विपरीतषेधे परम् इति सूत्रे दोषयिष्यते इति उच्यते। तदपि वक्ष्यते अग्रे अन्नभट्टस्यापि अध्ययन अनन्तरम् उद्योतनानन्तरम् तस्यां प्रतीतायाम् इति शब्दशक्यत्वेन गृहीतायाम् इत्यर्थः। तस्याञ्च प्रतीतायाम् इति पूर्वमुक्तम्। किमिति गवादेशशब्दः भिन्नद्रव्यसमवेतां जातिम् अभिदधति तस्यां प्रतीतायां नाम गोत्वजातौ प्रतीतायां तदावेशात् तदवच्छिन्नं द्रव्यम् अपि प्रतीयते परिच्छिद्यते इत्याशयेन तत्र उक्तम्। तस्यां प्रतीतायाम् इति शब्दशक्यत्वेन गृहीतायां नाम सा जातिः एव शब्दशक्या इत्युक्ते शक्तिविषया इति। अतः एवं च अभिदधति इत्यस्य अभिधा विषयत्वेन गृह्णन्ति इत्यर्थः। अभिदधति इति इत्युक्ते अभिधा विषयतया तां व्यक्तिम् अथवा जातिं वा गृह्णन्ति इत्यर्थः।
प्रकृते तु जातिं गृह्णन्ति इत्याशयः। तदावेशात् इत्युक्ते तत्समवायात् इति। तदावेशात् जात्यावेशात् इत्युक्ते जातिसमवायात् व्यक्तिः अपि परिच्छिद्यते। प्रतीयते अविनाभावात् शब्दजन्य बोधविषयः भवति इत्यर्थः। व्यक्तिरपि प्रतीयते इत्युक्ते बोधविषयः अपि भवति। बोधविषयत्वमेव इति न, तत्र परिच्छिन्नत्वमपि उच्यते। अतः सा व्यक्तिरेव बोध्यते, अन्यजातीया व्यक्तिः अत्र न बोध्यते इति। अविनाभावात् किमर्थं सा व्यक्तिः कुतः भवति, कुतः भासते, अन्यः पदार्थः कुतो न भासते, लिङ्गं संख्या कारकं तस्यां यत्तो एतदपि अस्ति खलु। एतेऽपि धर्माः सन्ति, लिङ्गं संख्या कारकाणि इत्यपि। संख्यापि तस्यामेव व्यक्तौ अस्ति, कारकत्वमपि तस्यामेव व्यक्तौ वर्तते। लिङ्गमपि सत्वरजस्तमोगुणानाम् उपचय अपचय साम्यस्थितिरूपं लिङ्गमपि तस्यामेव व्यक्तौ वर्तते। यतः पदार्थतावच्छेदक सामानाधिकरण्येन लिङ्गं भासते इति उच्यते। गोत्वस्य पदार्थतावच्छेदक धर्मस्य यदधिकरणं नाम गौः अधिकरणं, तद्वत् सा एव गौः सत्वरजस्तमोगुणानाम् अपचयरूप स्त्रीत्वस्य अधिकरणम्। अतः पदार्थतावच्छेदक सामानाधिकरण्येन लिङ्गं भासते इति उच्यते। तथा च एतेऽपि धर्माः सन्ति, तत्र लिङ्गमपि वर्तते, संख्यापि वर्तते, कारकत्वमपि वर्तते। तथापि व्यक्तिरेव जातौ प्रतीतायां व्यक्तिरेव तत्र किमर्थं गृह्यते इत्युक्ते समवायात्। तदावेशात् तत् समवायात् प्रतीयते अविनाभावात् शब्दजन्यबोधविषयो भवति। सा व्यक्तिः किमर्थम् अभिधीयते इत्युक्ते अविनाभावः। व्यक्तेः जात्या सह यथा अविनाभावः, तद्वत् इतरस्य अविनाभावः नास्ति। यतः लिङ्गं सत्वरजस्तमोगुणानाम् उपचयादिरूपं लिङ्गमपि वर्तते, लिङ्गमपि अविनाभावेनैव भवति। यतः केवलान्वयी इति उच्यते, लिङ्गम् अर्थनिष्ठं केवलान्वयी इति उच्यते। तथापि एतत् लिङ्गं यद्वर्तते तत् व्यक्तिभान अनन्तरमेव भासते। यतः पदार्थतावच्छेदकरूपः यः धर्मः वर्तते, तस्य धर्मस्य आदौ प्रथमतः आश्रयाकाङ्क्षा भवति। नाम गोत्वरूपस्य जातिरूपस्य अर्थस्य आकाङ्क्षा आश्रयेणैव भवति। किन्तु गोत्वम् इति यथा जातिर्वर्तते, तद्वत् लिङ्गमपि वर्तते, तस्यापि आश्रयाकाङ्क्षा वर्तते। अतः तस्या नाम लिङ्गस्यापि आश्रयाकाङ्क्षा वर्तते, एवं जातेरपि आश्रयाकाङ्क्षा वर्तते। अतः स्वसजातीय लिङ्गापेक्षया, स्वजातीया इत्युक्ते पराश्रितत्वम् इति। जातेः अपि आश्रयः अपेक्षते, लिङ्गस्यापि आश्रयः अपेक्षते। अतः एकः कृते शकुन्तेषु योन्यश्चक्रान् न याचते इति उच्यते। चकोरपक्षि चातकपक्षी जलं भूमिस्थं न पिबति, तर्हि किं कर्तव्यम् इत्युक्ते अन्यं कञ्चन तथा मेघे विद्यमानं जलं याचते चेत् तथा सः दातुं समर्थः न भवति। अतः इन्द्रमेव याचते इत्युक्ते यः अन्यः दातुं न याच्यते इति उच्यते। कश्चित् अन्यः राजा वा अथवा कश्चित् लोके समर्थः इति यः चिन्त्यते, तं न याचते, किन्तु इन्द्रमेव याचते। किमर्थम् इत्युक्ते स्व अभिप्रेत जलं दातुम् इन्द्र एव समर्थः। इदानीं किमस्ति, यः
लोके धनकनकादिदाने समर्थः राजा सः इदानीं न याच्यते अनेन पक्षिणा। किमर्थं न याच्यते इत्युक्ते जलार्थं तेनापि इन्द्रः एव याचयितव्यः। तर्हि इदानीं किं जातं, राजा अपि एतत् समः जातः। तद्वदत्रापि जातेः अपि आश्रयाकाङ्क्षा वर्तते, लिङ्गस्यापि आश्रयाकाङ्क्षा वर्तते। अतः जात्यनन्तरं लिङ्गं साक्षात् किमर्थं न भासते इत्युक्ते जात्यनन्तरम् आश्रयाकाङ्क्षा अस्ति इति कृत्वा आश्रयः एव आकाङ्क्ष्यते, नाम व्यक्तिरेव आकाङ्क्ष्यते। लिङ्गम् इत्युक्ते तस्यापि पुनः आश्रयाकाङ्क्षा वर्तते, अतः तत् लिङ्गं न आकाङ्क्षते। अतः लिङ्गभानं तदा न भवति, आश्रयभानमेव भवति, यतः लिङ्गस्यापि आश्रयाकाङ्क्षा वर्तते। अतः पराश्रितलिङ्गभानापेक्षया आश्रयभानमेव प्रथमतः भवति इति। अतः तदेव अविनाभावः इति उच्यते। अविनाभावः इत्युक्ते जातेः व्यत्यासः अविनाभावः, लिङ्गस्यापि व्यत्यासः अविनाभावः, किन्तु लिङ्गस्य जात्या अविनाभावः इति नास्ति। अविनाभावात् शब्दजन्यबोधो विषयो भवति इत्यर्थः। प्रत्ययः नाम ज्ञानम्, अभिन्नप्रत्ययः अभेदज्ञानम्, उपलक्षणभावेन इति शक्यतावच्छेदकत्वेन इत्यर्थः। उपलक्षणभावेन इत्युक्ते शक्यतावच्छेदकत्वेन, वस्तुतः उपलक्षणम् इत्युक्ते अवाच्यम् इति न। प्रकृते तु अवच्छेदकतया शक्या जातिश्चेत् शक्यतावच्छेदकत्वं व्यक्तो वर्तते। अतः शक्यतावच्छेदकत्वेन रूपेण उपलक्षणभावेन तद्भासते उच्यते। तत्र तु न शक्तिः इति मञ्जूषायां प्रतिपादितम्। भाष्ये जात्याख्यायामिति व्यक्तौ पदार्थे सम्पन्नाः व्रीहयः इति व्यक्तिबहुत्वात् बहुवचनं सिद्धमेव इति व्यर्थं तत् स्यात् इति भावः। व्यक्तौ व्यक्तिः पदार्थः इति उच्यते, तदानीं सम्पन्नाः व्रीहयः इति इत्यत्र व्यक्तिगतबहुत्वमस्ति इति कृत्वा व्रीहिव्यक्तयः याः वर्तन्ते तासां बहुत्वमस्ति इति कृत्वा तदानीं बहुवचनम् उपपन्नमेव भवति। अतः तत् स्यात् इत्युक्ते जात्याख्यायाम् इत्यस्य तत्र प्रयोजनं नास्ति। स्वरूपाणाम् इति आकृतेः एकत्वात् एव एकशब्दप्रयोगोपपत्तौ तदुक्तिसम्भवः व्यक्तिपक्षः एवेति भवः। स्वरूपाण आकृतेः एकत्वात् एकशब्दप्रयोगः क्रियते चेदेव उपपत्तिर्भवति। तदानीं तत्र जातेः उक्तिसम्भवः एव नास्ति, यतः जातिरेव नास्ति, केवलं व्यक्तिरेव अर्थः। तदानीं व्यक्तिपक्षः उक्तिसम्भवः उक्तिविषयः भवति इति वक्तव्यं चेत् तत् कथं वक्तुं शक्यते इति चेत् स्वरूपाणाम् एकशेष एकविभक्तौ इति उच्यते। तदानीम् आकृतेः एकत्वादेव एकशब्दप्रयोगोपपत्तौ तदुक्तिः इत्युक्ते एकशेष एकविभक्तौ इत्यत्र एक इति तद् नापेक्षते। न च आकृतपक्षेऽपि अक्षाः पादाः इत्याद्यर्थं स आवश्यकः इति वाच्यम्। अक्षाः पादाः इति तत्र जातिरस्ति इति कृत्वा जातिपक्षः अपेक्षते इति चेत् तथा न। तावतेषु काञ्चिदेकां जातिं स्वीकृत्य तस्याः एव शब्दवाच्यत्वं परम्परया अत्र व्यक्तिप्रत्ययः इति स्वरूपसूत्रे कैयटेनेव वक्ष्यमाणत्वात्। अक्षाः पादाः इत्याद्यर्थम् इत्यस्य इदं तात्पर्यम् अक्षत्वजात्याश्रयव्यक्तयः अनेकाः वर्तन्ते इत्यत्र
अक्ष इत्यनेन बहुविधाः अक्षाः उच्यन्ते। अक्षाः इत्यनेन पद्माक्षाः अपि वर्तन्ते, एवमेव चक्राक्षा अपि वर्तन्ते, स्थूलाक्षा, वेणुयष्टिः तद् सोऽप्यर्थः वर्तते। एवं देवनार्थं क्रीडार्थमपि अक्षाः वर्तन्ते। तत्र ते अक्षाः भिन्नाः। अक्षाः दीव्यन्तां, भोज्यन्तां, दीयन्ताम् इति एवं प्रयोगाः सन्ति। तत्र इदानीम् उच्यते किमिति आकृतिपक्षेऽपि अक्षाः एवमेव पादाः इत्यत्रापि। पादः इत्यनेन भागः इत्यर्थः उच्यते। एवं प्राण्यवयवविशेषः अपि पादशब्देन उच्यते। एवञ्च अक्षाः पादाः इत्याद्यर्थं सः आवश्यकः इति वाच्यम्। नाम जातिपक्षः आवश्यकः इत्युक्ते तथा न तावतीषु काञ्चिदेकां जातिं स्वीकृत्य तस्याः एव शब्दवाच्यत्वम्। नाम विभिन्नाः याः जातयः वर्तन्ते तास्वपि काचित् एका जातिः अपि अस्ति। नाम त्रिष्वपि काचिदेका विलक्षणा जातिः इत्यपि वक्तुं शक्यते इति। यथा द्रव्यत्वजातिः द्रव्येष्वेव भवति, गुणत्वजातिः गुणेष्वेव भवति, क्रियात्वजातिः क्रियास्वेव भवति। किन्तु द्रव्यगुणकर्मसु विद्यमाना एका अन्या जातिः सत्ताख्या जातिः इत्यपि तैः स्वीक्रियते। अतः तत्त्वदत्रापि अक्षाः पादाः इत्यादिषु अपि देवनाक्षाणां, भोज्याक्षाणां तथा भेदः अस्ति चेदपि त्रिषु अनुगता काचित् जातिः स्वीक्रियते इति। यथा द्रव्यगुणकर्मसु सत्ता जातिः इतिवत् तद्वत् विभिन्नजातीयाक्षेषु अक्षत्वम् इति व्याप्यापेक्षया विभिन्ना काचित् जातिः स्वीक्रियते। तावतीषु काञ्चिदेकां जातिं स्वीकृत्य तस्याः एव शब्दवाच्यत्वं स्वीक्रियताम्। परम्परया व्यक्तिप्रत्ययः इति स्वरूपसूत्रे कैयटः अपि वदति। जातो न जातिः इति परेषां दर्शनं न अस्माकम् इति तत्र। तथा जातौ जातिः इति न भवति, एकस्यां जातौ पुनः जात्यन्तरं न भवति इति। तत् परेषाम् इतरेषां तद्दर्शनम्। अस्माकं मते जातावपि जातिः भवति। अतः द्रव्यगुणकर्मसु विद्यमाना सत्ता जातिः व्यापकत्वात् परापि स्यात्, व्याप्यत्वात् अपरापि च इति काश्चन जातयः पराः जातयः भवन्ति, काश्चन जातयः अपराः जातयः भवन्ति, काश्चन जातयः परापराः भवन्ति। सर्वजात्यपेक्षया अत्यन्तं बृहती जातिस्तु सत्ता जातिः इति उच्यते। तर्हि जातौ अपि जातिः स्वीकृता। तथा च अत्रापि एवं अक्षाः इत्यादिषु काचित् जातिः अत्र अस्माभिः स्वीकर्तव्या भवति इत्याशयः। इति च तत्रोक्तं स्वरूपसूत्रे उक्तम्। अवशिष्टं पुनः श्वः प्रातः पठामि। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। यथाग्निर्दाहिका शक्ति
सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्।